भगवते वासुदेवाय। कृष्णं नारायणं वन्दे, कृष्णं वन्दे व्रजप्रियं, कृष्णं देपायनं वन्दे, कृष्णं वन्दे पृथासुतं। सच्चिदानन्दरूपाय विश्वोपत्यादिहेतवे तापत्रविनाशाय श्रीकृष्णं वयं नमः। यं प्रव्रजन्तमनुपेतं पेतकृत्यं देपायनो विरहकातर आजुहाव। पुत्रेति तन्मयतया तर्वो विनेदु स्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषेषु तमासीन्न विवादमहामहिमतिं कथमृतरसस्वादकुशला शौनको अब्रवीत्। शौनक उवाच अज्ञानध्वान्तविध्वंसकोटिसूर्यसम्प्रभ श्रुताख्याहि कथासारं मम कर्णरसायनम्। भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् मायामोहनिरासस्य वैष्णवो क्रियते कथम्। इह घोरे कलो प्रायो जीवा शतसुरतं गता कलेशाक्रान्तस्य तथैव शोधने किं परायणम्। श्रेयसां यदवेक्षेह पावनानं च पावनं कृष्णाप्राप्तिकरं शाश्वतसाधनं तददाधुना। चिन्तामणिर्लोकसुखं सुरद्रुस्वर्गसम्पदं प्रयच्छति गुरुः प्रीतो वैकुण्ठं योगिदुर्लभम्। सुत उवाच प्रीतिशोनं चितेते हातो वच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनम्। भक्तयोगवर्धनं यच्च कृष्णसन्तोषहेतुकं तदहं ते विधास्यामि सावधानतया शृणु। क्यालव्यालमुखग्रास त्रासनिर्वाणस्य हेतवे श्रीमद्भगवतं शास्त्रं खलु किरीटभासितम्। एतस्मादपरं किञ्चिन् मनः शुध्यते न विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत। परीक्षिते कथं वक्तुं सभायां संस्थिते सुखे सुधाकुम्भगृहीत्वेव देवस्तत्र समागमनम्। सुखं न तत्त्ववदनं सर्वे स्वकार्यकुशलः सुरः कथासुधं प्रयच्छस्व गृहीत्वेव सुधामिमाम्। एवं विनिमये जाते सुधारागप्रवीयताम्। प्रपश्यामो वयं सर्वे श्रीमद्भगवतामृतम्। त्वासुधा क्वा कथा लोके का च क्वाकमरिणमहाम्। ब्रह्मरातो विचार्येव तदा देवाञ्च हास्यः। अभक्तस्तास्वविज्ञान न तदोषकथामृतम्। श्रीमद्भगवती वार्ता सुराणामपि दुर्लभा। राज्ञो मोक्षं
वीक्षया पुरा धातपि विस्मिताः सत्यलोके तुलं वरद्वा तुलयत साधानान्यजः लघुन्नन्यानि जातानि गौरवेण इदं महत् तदा ऋषिगणा सर्वे विस्मयं परमं यजु मेनिरे भगवद्रुपा शास्त्रं भागवतं खलु पठानात् श्रवणात् सघो वैकुण्ठफलदायकं सप्ताहेन श्रुतं चेतत् सर्वथा मुक्तिदायकम् सनकाघे पुरा प्रोक्तं नारदाय दयापरे यद्यपि ब्रह्मसम्बन्धाच्युतमेतत् सुरक्षिणा सप्ताहश्रवणविधि कुमारे इष्टस्य भाषिता शौनक उवाच लोकविग्रहमुक्तस्य नारदस्य स्थिरस्य च विधिस्रवे कुतः प्रीति संयोगः कुत्र ते सः सुत उवाच अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकं शुकेन मम यत् प्रोक्तं रहस्यं विचार्य च एकदा हि विशालायं चत्वाररिषयो मला सत्सङ्गार्थं समायाता ददृशुस्तत्नारदं कुमारः ऊचु कथं ब्रह्मानन्देन मुखं कुतश्चिन्तातुतरो भवान् त्वरितं गम्यते कुत्र कुतश्चागमनं तव इदानीं शून्याचितोऽसि गतविक्तो यथा जना तवेदमुक्तस्य नोचितं वद कारणम् नारद उवाच अहं तु पृथ्वीं जातो ज्ञात्वा सर्वोत्तमामिति पुष्करं च प्रयागं च काशीं गोदावरी तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमादुकुतीर्खेखु भ्रममाण इतस्ततः नापश्य कुत्र चिक्षरमा मनसन्तोषकारिकं कलिनाधर्ममित्रेण धारयं वादिताधुना सत्यं नास्ति तपः शौचं दयादानं न विद्यते उदम्बवारिणो जीवा वराकाकोटभाषिणा मन्दासु मन्दमतयो मन्दभाग्या धृता पाषाण्डनिरता सन्तो विरक्तः सपरिगृहा तरुणे प्रभूता गेहे श्यालको बुद्धिदायका कन्या विक्रायिणो लोभदम्पतीनाम च कल्कनम् अस्त्रामाजवने रुद्रतीर्थानि सरितता देवतायतन्यन्त्र दृष्टिर्नष्टामि भूरिशा नायोगिं नैव सिद्धो वा न ज्ञानी सक्रियो नरा कलिता वानालेन नागा साधनं भस्मतां गतिम् अटशूलं जनपदा शिवशूलद्विजातया कामिन्नं केशशूलिन्या सम्भवन्ति कलाभिः एवं पश्यन् कलेर्दोषान् पर्यटन् निहमहं जामुनाम तत्पापन्नो यत्र लीला हरिर्भूता तत्र शर्यायं मया दृष्टं श्रूयतां तन्नं स्वर एव कातु तरुणी तत्र निसृण्णखिन्नमानसा विरोधो पतितो पाशर्वे निःसन्तावचेतानो शुश्रूषन्ति प्रबोधन्ति रुदति ततयो पुरा दश दिक्षु
निरीक्षन्ति रक्षितारं तिजा वपु विजयमान शतस्त्रीभिर्बोधमानमुहुर्मुहुः दृष्ट्वा दुरागतासोऽहं कौतुकेन तदन्तिकं नादृष्ट्वा चोथिता बालविहला चाब्रवीदच्च बालोवाच भो भो साधो क्षणं तिष्ठं मञ्चिन्ता विनाशाय दर्शनं तं लोकस्य सर्वथागहरं परं बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेद् भूरि भवतो दर्शनं तदा नारद उवाच याञ्चिन्तका विमोते वा नार्या का वदलोचना वद देवी सविस्तारं स्वस्य दुःखस्य कारणं बालोवाच अहं भक्तिरिति ख्यातैमो धन्यो मतो ज्ञानवैराग्यमानो कार्ययोगेन जर्जरो गन्धकासरितक्षेमा सेवार्थं समागता तथापि न च मे श्रेयात् न सुररेरपि इदानीं शृणुमदारतः सच्चित्तस्त्वं तपोधन वार्ता मे विपतास्ति न श्रुत्वा सुखावः वन्दं द्रविडेशाहं वृद्धि कर्णाटके गता क्वचित् महाराष्ट्रे गुर्जरे जीर्णतां गता तत्र घोरकरेण योगात् पाखण्डे खण्डितातङ्ग दुर्बलाहं क्षीरं जाता पुत्राभयं स मन्दतामा वृन्दावनं पूना नवीनेव सुरासुरूपिणी जातहं युतिसंज्ञा कपृष्ठरूपं दुःसाम्प्रतं इमो तु सहितावत्रा सुतो मे क्लिश्यतस्रामात् इदं निष्ठानं परित्यज्य विदेशं गम्यते जरमया जरत्वं समायातो ते दुःखेन दुःखिता साहं ततरणे कस्मात् सूतो वृथा विमोकुता तदयाणं सहचारित्वा द्वैपत्यकुतं स्थितं घटते जरठं माता तरुणोत्तन्यावीति अहं शोचामि चात्मानं विषम्यायाविष्टमानसा वदं योगनिधे धीमानकारणं चात्र कि भवेत् नारद उवाच ज्ञानेनात्मानि पश्यामि सर्वमेतदात्मवानघे न विषादस्वया कार्यो हरिशं ते करिष्यति सूत उवाच क्षणमात्रेण तज्ज्ञात्वा वाक्यमुचे मुनीश्वरः नारद उवाच शृणुष्वावाहिता बाले योगे यदारुणं कलिहतेन लुप्ता सदाचारो योगमार्गस्थ जना अधासुरायन्ते शास्त्रदुष्कर्मकारणे दिहं सन्तो विषादन्ति प्रहस्यन्ति हासाधवा धते धैर्यं तु यो धीमानं स धीरा पाखण्डोऽथा अस्त्रे प्रस्यायानवालोक्यं शेषभारिखरीधरा वर्षे वर्षे क्रमा जाता मङ्गलं नापि दृश्यते न त्वामपि सुते साकं कोऽपि पश्यति न उपेक्षिताननुरागा जरत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्तरुणी नमादन्नं वृन्दावनं तेन भक्तिर्नित्यन्ति यत्र च तत्रेमो ग्राहका भावान् जरामपि मुञ्चताः किञ्चिदात्मा सुखनेह प्रसुप्तिर्मन्यतेऽन्योन्यो भक्तिरुवाच कथं परीक्षिता राज्ञस्थापितो सुखी कलिप्रवृत्तिरेतो खलु सर्वशरः कुत्र गतो महान् कारुण्यपारेण हरिन्नापया धर्मा कथमिच्यते इमामे संशया छिन्दित्वदाच सुखिता तास्महं नारद उवाच
यदि दृष्टस्तवाबाले प्रेमता श्रवण कुरु सर्वं वक्ष्यामि ते भद्रे कसमलं ते गमिष्यति यदा मुकुन्दो भगवान् क्षमा स्वपदागता तदिदानात् कलिरायता सर्वसाधनबाधक दृष्टोद्दिग्विजये राज्ञा दीनवक्षणं गता न मायामारण्योऽयं सारंग इव सारभूका जत्फलं नास्ति तपसं न योगिन समाधीनां तत्फलं लभते सम्यकलो केशवकीर्तनात् एककारं कलिदृष्ट्वा सारवत्सार निरसं वा विष्णुराता स्थापितत्वान् कालिदानं सुखाय च कुकर्माचरणात् सारं सर्वतो निर्गतोऽधुना न संस्थे भूमबीज हे बीजहीना स्तुखं यथा विप्रेर्भागवती वार्ता गेहे गेहे जने जने करितं करणेन कथा सारस्ततो गता अत्युग्रभूरिकर्मणो नास्तिकारोरवाजनात् तिष्ठन्ति दीर्घे कुतीर्थसारस्ततो गता कामक्रोधमहालोभ तृष्णा व्याकुलचेतसा ते अपि तिष्ठन्ति तपसि तपः सारस्ततो गता मनसा जायया लोभादम्भतपाखण्डश्रयात् शास्त्रनभ्यासेवा ध्यानयोगफलं गतं पण्डितास्तु कलत्रेण रमन्ते महिका इव पुत्रस्योत्पादने दक्ष अदक्ष मुक्तिसाधने न हि वैश्रमता कुत्र सम्प्रदाया पुरसरा एवं प्रलयतं प्रापतो वस्तु सारं स्थले स्थले अयं तु युगधर्मो हि वर्ते ते कस्यदूषणम् अतस्तु पुण्ड्रीकाक्ष सहते निकटे स्थिता सुत उवाच इति तदर्चनं श्रुत्वा विस्मयं परं गता भक्तिरुचे वचो भूया श्रूयतां तच्च शौनका भक्तिरुवाच सुरर्षित्वा हि धन्योऽसि भाग्येन समागता साधूनां दर्शनं लोके सर्वसिद्धिकरं परं जयति जयति माया यस्य कायाधवस्ते वचरचनमेकं केवलं चाकलव्यया ध्रुवपदमपि जातो जत्कृपातो ध्रुवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि।